ಶ್ರೀಗುರುಭ್ಯೋ ನಮಃ. ಜನ್ಮನಾ ವೇದಾಂತಿ. आचार्यः शङ्करः लोकसञ्चारं कुर्वन् कदाचित् कञ्चित् ग्रामं प्राप्तवान्. तत्र प्रभाकरः नाम कश्चन गृहस्थः 12 वर्षीयेण जडबुद्धिना पुत्रेण सह आगत्य आचार्यं प्रणम्य अवदत्, आचार्यवर्य, अयं मम पुत्रः आजन्मनः मूढः इव, केनापि सह न भाषते, सदा जडबुद्धिः इव तिष्ठति. एतादृशस्य भावी जीवनं कथं सुखमयं भवेत् इति महती चिन्ता मम. कृपया भवान् आशीर्वादेन अनुगृह्य अस्य जडबुद्धितां निवारयतु इति. शङ्कराचार्यः तस्य बालकस्य मुखमेव निर्निमेषम् अपश्यत्. अपूर्वं तेजः तत्र दृष्टं तेन. सः तं बालकं स्वसमीपम् आहूय प्रीत्या अपृच्छत्, भोः, भवान् कः? किमर्थम् अत्र आगतं भवता इति. तदा सः बालकः अवदत्, भगवन्, नाहं देवः, यक्षः, ब्राह्मणः, क्षत्रियः, वैश्यः, शूद्रो वा, न ब्रह्मचारी, न गृहस्थः, न वा वानप्रस्थी, न कुलं, न वा आश्रमः मम. भगवतः अंशरूपः अहम् इति. यः मन्दमतिः इति सर्वैः चिन्तितम् आसीत्, सः यत् अवदत् तस्य श्रवणात् सर्वे आश्चर्येण स्तब्धाः. पिता अपि महत् आश्चर्यं प्राप्नोत्. सः शङ्कराचार्यं भक्त्या प्रणम्य अवदत्, आचार्यवर्य, भवतः अनुग्रहस्य कारणतः मम पुत्रः स्पष्टतया वक्तुं समर्थः जातः, किन्तु तेन यदुक्तं तत्तु नितरां विलक्षणम् इति. तदा शङ्कराचार्यः अवदत्, न विलक्षणं किमपि. वयं सर्वे नामकुलादीनां सम्बन्धं स्वस्य कल्पयामः. नामवर्णकुलादिकमेव वास्तविकं भावयामः, किन्तु आत्मनः न नाम, न कुलं, न वा वर्णः. नाम मातापितृसम्बन्धः, कुलसम्बन्धः, वृत्तिसम्बन्धः इत्यादयः तु अस्य देहस्य. देहे विनष्टे आत्मनः न नाम, न कुलं, न वा अन्यः सम्बन्धः. आत्मबुद्ध्या यदा चिन्त्यते तदा भगवत्स्वरूपमात्रम् अवगम्येत. भवत्पुत्रः बाल्ये एव तत् अवगतवान् अस्ति. अयमस्ति महात्मा, जन्मना एव वेदान्ती अयम्. एतं मया सह प्रेषयतु भवान्. यदि गृहे एव अयं तिष्ठेत् तर्हि जडमतित्वेन जनाः एतं निन्देयुः. आचार्येण यत् तत्त्वं विवृतं तत् न अवगतं प्रभाकरेण, तथापि एकं तु अवगतम्. आचार्येण सह प्रेषणात् मम पुत्रः प्रगतिं प्राप्नुयात् इति. अतः सः आचार्येण सह पुत्रं सहर्षं प्रेषितवान्. पितुः अनुज्ञां प्राप्य शङ्कराचार्येण सह निर्गतः सः बालः गच्छता कालेन महावेदान्ती जातः. आत्मस्वरूपादिकं हस्तस्थम् आमलकम् इव तस्य स्पष्टम् आसीत् इत्यतः शङ्कराचार्यः तस्य नाम कृतवान् हस्तामलकः इति. शङ्कराचार्यस्य प्रमुखेषु 4 शिष्येषु अन्यतमः सन् हस्तामलकाचार्यः पश्चिमदिशि प्रतिष्ठापितस्य द्वादकापीठस्य प्रथमगुरुः जातः.
अद्यापि तं जगद्गुरुं भावयन्ति जनाः।